Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Gajendra Moksha Stuti. Chanting the Gajendra Moksha Stotra is believed to bring various benefits, including overcoming life's difficulties, removing negativity and obstacles, calming the mind, and cultivating devotion to Lord Vishnu. It is also thought to help with financial troubles, resolve conflicts, and bring peace to ancestors' spirit. जिजीविषे नाह मिहामृया की मन्तर्बहिश्चारुत एभ योन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोका वरणस्य मोक्षम् जिजीविषे नाह मिहामृया की मन्तर्बहिश्चारुत एभ योन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोका वरणस्य मोक्षम् जिजीविषेनाहमिहामृया की मन्तर्बहिश्चारुत एव योन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोका वरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम विश्वं विश्व वेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् सोऽहं विश्वसृजं विश्वम विश्वं विश्व वेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् सोऽहं विश्वसृजं विश्वम विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्दितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् योगरन्दितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् योगरन्दितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यम सह्यवेग शक्ति त्रयायाखिल द्विगुणाय प्रपन्न पालाय दुरन्त शक्तये कतीन्द्रियानामनवाप्य वर्त्मने नमो नमस्तुभ्यम सह्यवेग शक्ति त्रयायाखिल द्विगुणाय प्रपन्न पालाय दुरन्त शक्तये कतीन्द्रियानामनवाप्य वर्त्मने नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिल द्विगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियानामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्चक्त्याहं धिया हतं तं दुरत्यय
माहात्म्यं भगवन्त मितोऽस्म्यहम् नायं वेद स्वमात्मानं यच्चक्त्याहं धिया हतं तं दुरत्यय माहात्म्यं भगवन्त मितोऽस्म्यहम् नायं वेद स्वमात्मानं यच्चक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्त्वदात्तमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदासु यतो गजेन्द्रः तं तत्त्वदात्तमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदासु यतो गजेन्द्रः तं तत्त्वदात्तमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मती हरिं क उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन् नमस्ते सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मती हरिं क उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिलगुरो भगवन् नमस्ते सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं क उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरमाह कृच्छ्रान्
नारायणाखिलगुरो भगवन्नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सङ्ग्राहमासु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरीना गजेन्द्रं सम्पश्यतां हरिर्मुमोच दुच्छ्रियाणाम्। तं वीक्ष्य पीडितमजः सहसावतीर्य सङ्ग्राहमासु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरीना गजेन्द्रं सम्पश्यतां हरिर्मुमोच दुच्छ्रियाणाम्। तं वीक्ष्य पीडितमजः सहसावतीर्य सङ्ग्राहमासु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमोच दुःश्रियाणाम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रोपाख्याने द्वितीयोऽध्यायः समाप्तम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रोपाख्याने द्वितीयोऽध्यायः समाप्तम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रोपाख्याने द्वितीयोऽध्यायः समाप्तम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare Hare
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.